नान्यं गुणेभ्यः कर्तारम् यदा द्रष्टानुपश्यति। गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। न अन्यं गुणेभ्यः कर्तारं यदा द्रष्टा अनुपश्यति, गुणेभ्यः च परं वेत्ति मद्भावं सः अधिगच्छति। नान्यं गुणेभ्यः कर्तारम्, नान्यं गुणेभ्यः कर्तारम् यदा द्रष्टानुपश्यति, यदा द्रष्टानुपश्यति, गुणेभ्यश्च परं वेत्ति, गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति, मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति, नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति, गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति, गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति, गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति। नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति, गुणेभ्यश्च परं वेत्ति मद्भावं।